हरिः ॐ अम्बे अम्बिकेऽम्बालिके न मानयति कश्चन ससस्यशवकाः सुभद्रिकाङ्कां पीलवासिनीं दुर्गे स्मृता हर्षिभीतिमशेषजन्तो स्वस्तये स्मृता मतिमतीव शुभान् ददासि। दारिद्र्यदुःखभयहारिणिकात्मदन्या सर्वोपकारकरणाय सदार्द्रचित्ता। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। पाद्यपूजनार्थे दिव्यचन्दनं समर्पयामि। त्वां गन्धर्वा अखनौस्त्वामे।